धन्वन्तरी स्तोत्रम्। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामय विनाशनाय
त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः सृग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंसांससम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वस्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति
सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंसांससम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वस्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं
शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंसांससम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं
भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरास्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वस्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरास्थिताच्च
ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय शर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वस्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी
योगो यमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंसांससम्भवः धन्वन्तरीरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वस्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगो यमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र
मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंसांससम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वस्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम्
एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः सृग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंसांससम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आसु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरास्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः
पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुक्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरा स्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमासु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः।
धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणोक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासामहोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेद्रगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचिधन्वन्तरेरिततरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गसुगधन्वन्तमायिषु वितन्वन्ममाब्धितनय शोन्वन्ततात्मकृततन्वन्तरा वयवतन्तवन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आसुहन्तिः यज्ञे च भागममृतायुरवापचार्धा आयुष्य वेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्शनः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरि स्तोत्रम संपूर्णम। आज के दिन आपने यदि इस स्तोत्र के 11 पाठ श्रवण कर लिए तो वर्ष भर कभी भी धन का भाव नहीं रहेगा, जीवन स्वस्थ रहेगा, घर में सुख शांति समृद्धि व्यापार की वृद्धि रहेगी और कोई बीमारी भी नहीं आएगी। पाठ आप अवश्य श्रवण करें। यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।